हरिः ॐ कौसल्या सुप्रजा रामपूर्वा सन्ध्या प्रवर्तते उत्तिष्ठ नरशार्दूला कर्तव्यम् दैवमान्निकम् कौसल्या सुप्रजा रामपूर्वा सन्ध्या प्रवर्तते उत्तिष्ठ नरशार्दूला कर्तव्यम् दैवमान्निकम् उत्तिष्ठोत्तिष्ठ गोविन्द उत्तिष्ठ गरुडध्वजा उत्तिष्ठ कमलाकान्ता त्रैलोक्यम् मङ्गलम् कुरु उत्तिष्ठोत्तिष्ठ गोविन्द उत्तिष्ठ गरुडध्वजा उत्तिष्ठ कमलाकान्ता त्रैलोक्यम् मङ्गलम् कुरु मातः समस्तजगताम् मधुकैटभारेः पक्षो विहारिणि मनोहर दिव्यमूर्ते श्रीस्वामिनि स्थितजनप्रियदानशीले श्रीवेङ्कटेशदयिते तव सुप्रभातम् मातः समस्तजगताम् मधुकैटभारेः पक्षो विहारिणि मनोहर दिव्यमूर्ते श्रीस्वामिनि स्थितजनप्रियदानशीले श्रीवेङ्कटेशदयिते तव सुप्रभातम् तव सुप्रभातमरविन्दलोचने भवतु प्रसन्नमुखचन्द्रमण्डले इति शङ्करेन्द्रवनिताभिरक्षिते वृषशैलनाथरजिते दयानिधे अत्यादिसप्तरिषजस्तमुपास्य सन्ध्याम् आकाशसिन्धुकमलानि मनोहराणि पादाजपादयुगमर्चयितुम् प्रपन्नाः शेषाद्रिशेखर विभो तव सुप्रभातम्।